परमेश्वरप्रीत्यर्थम् अद्य पूर्वोक्तगुणविशेषविशिष्टायामस्याम् अमावास्यायां श्रीकृतो परमेश्वरप्रीत्यर्थं शिथिरार्यकृत गंगावतरणमहोत्सवरमणे गंगाभागीरथीपूजां करिष्ये। आदौ कलशपूजां करिष्ये। कलशं गन्धपुष्पाक्षतैरभ्यर्च्य कलशस्य मुखे विष्णुः कंठे रुद्रस्माश्रितः मूले तत्र स्थितो ब्रह्मा मध्ये मातृगणाः स्मृताः कुक्षौ तु सागरात् सर्वे सप्तद्वीपावसुन्धरा ऋग्वेदोऽथ यजुर्वेदः सामवेदोऽप्यतरुणः गङ्गैश्च सीताः सर्वे कलशाम्बुसमाश्रिताः गङ्गे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु सर्वे समुद्राः सरतस्तीर्थानि त्रिदाकृताः आयान्तु देव पूजार्थं दुरितक्षयकारकाः पूजाद्रव्याणि प्रोक्ष्य आत्मानं च प्रोक्ष्य चतुर्भुजां त्रिनयनां शुद्धस्फटिकसन्निभां ध्यायेहं मकरारूढां शुभ्रवस्त्रां शुचिस्मितां ध्यायामि हरिणीं सुवर्णरजतस्थितां चन्द्रां हिरण्मयी लक्ष्मीं विष्णुपादाब्जसम्भूते विश्वनाथशिरस्थिते आवाहयामि गंगे त्वां भक्ताभीष्टफलप्रदे तां न आवहजातवेदो भृक्षन्तीदं मुक्तारत्नसुवर्णादि खचितं सुन्दरं शुभं सिंहासनं प्रदास्यामि गृहाण सुखशासने मकरासने अश्वपूर्वामृतमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीं सिन्ध्वादिसरिदद्भूतं गन्धपुष्पसमन्वितं पाद्यं ददाम्यहं देवी प्रसीद परमेश्वरी कांसोऽस्मितां हिरण्यप्राकारामाद्रां ज्वलन्तीं तृप्तां पद्मे स्थितां पद्मवर्णां ब्रह्मणः करकोद्भूते गंगे त्रिपथगामिनी गृहाणार्घ्यं प्रदास्यामि जह्नुकन्ये नमोऽस्तु ते चन्द्रां प्रभासां सुवर्णकलशानीतं नानागन्धसुवासितम् आचम्यतां मया दत्तं गृहाणामृतवार्षिणी आदित्यवर्णे तपसोऽधिजातो पयोदधिघृतं क्षौद्रं रम्भाफलसमन्वितं पञ्चामृतमिदं देवी स्वीकुरुष्व महेश्वरी उपैतु मां देव नर्मदा यमुना सिन्धु गोदावर्याहृतैर्जलैः स्नापयामि शिवे भक्त्या भागीरथि नमोऽस्तु ते क्षुत्पिपासामलां ज्येष्ठामलक्ष्मीं वैदूर्यपद्मरागादिं खचितं मेखलान्वितं सुवर्णसूत्रसंयुक्तं क्षौमं दास्यामि गृह्यताम् नित्यपुष्टाङ्करीषिणीं ईश्वरीं सर्वभूतानां मलयाचलसम्भूतं कस्तूरीकुङ्कुमान्वितं कर्पूरमिश्रितं गन्धं गृहाण परमेश्वरी अक्षतान् शालि सम्भूतान् हरिद्राकुङ्कुमान्वितां पूजार्थं संगृहाणे मानक्षय्य फलदायिनी मनसः काममाकूतिं
वस्त्रकैङ्कर्यमाणिक्यपद्मरागादिनिर्मितं कङ्कणं करशोभार्थं कामितार्थफलप्रदे कर्दमेन प्रदा भूता मयि सम्भव कर्दम यम्बासे मे कुले मातरं पद्ममालिनीं केतकी तुलसी बिल्वमल्लिका कमलादिभिः पुन्नागैः अर्चयामि त्वां गृहाणामरवन्दिते पुष्पैः पूजयामि पापपर्वतनाशिन्यै नमः पादौ पूजयामि भक्तवत्सलायै नमः गुल्पौ पूजयामि जगद्धात्र्यै नमः जङ्घे पूजयामि जाह्नव्यै नमः जानुनी पूजयामि शैलस्तुतायै नमः ऊरू पूजयामि समुद्रगामिन्यै नमः कटिं पूजयामि मकरारूढायै नमः गुह्यं पूजयामि आनन्दवर्धिन्यै नमः अघनं पूजयामि गङ्गायै नमः नाभिं पूजयामि जगत्कुक्ष्यै नमः उदरं पूजयामि विशालवक्षसे नमः वक्षस्थलं पूजयामि ह्लादिन्यै नमः हृदयं पूजयामि सुस्तन्यै नमः स्तनौ पूजयामि तरङ्गिण्यै नमः पार्श्वौ पूजयामि उन्नतकण्ठ्यै नमः कण्ठं पूजयामि त्रैलोक्यसुन्दर्यै नमः स्कन्धौ पूजयामि अमृतकलशहस्तायै नमः हस्तान् पूजयामि लीलासुखधारिण्यै नमः बाहून् पूजयामि विद्याप्रकाशिन्यै नमः मुखं पूजयामि त्रैलोक्यवासिन्यै नमः ललाटं पूजयामि सुनासिकायै नमः नासिकां पूजयामि मकरकुण्डलधारिण्यै नमः श्रोत्रे पूजयामि बिम्बोष्ठ्यै नमः ओष्ठौ पूजयामि अनाथलक्ष्म्यै नमः अधरं पूजयामि चञ्चलगत्यै नमः जिह्वां पूजयामि अलघनन्दायै नमः गण्डस्थलं पूजयामि तिलकधारिण्यै नमः फालं पूजयामि ज्ञानरूपिण्यै नमः चुबुकं पूजयामि अमृतबिम्बायै नमः अलकान् पूजयामि भीमस्यै नमः शिरः पूजयामि भागीरथ्यै नमः सर्वाण्यङ्गानि पूजयामि गङ्गायै नमः श्रीविष्णुपादाब्जसम्भूतायै नमः हरवल्लभायै नमः हिमाचलेन्द्रतनयायै नमः गिरिमण्डलगामिन्यै नमः तारकामणिजन्यै नमः जनन्यै नमः सगरात्मजतारिकायै नमः सरस्वती समायुक्तायै नमः सुघोषायै नमः सिन्धुगामिन्यै नमः भागीरथ्यै नमः भगवत्यै नमः भागीरथरथानुगायै नमः त्रिविक्रमपदोद्भूतायै नमः त्रिलोकपथगामिन्यै नमः क्षीरशुभ्रायै नमः बहुक्षीरायै नमः श्रीवृक्षसमाकुलायै नमः त्रिलोचनजटावासायै नमः ऋणत्रयविमोचिन्यै नमः त्रिपुरारिशिरश्चूडायै नमः जाह्नव्यै नमः तनभीतिहेतवे हृते नमः नथभीतिहृते नमः अव्ययायै नमः नयनानन्ददायिन्यै नमः नगपुत्रिकायै नमः निरञ्जनायै नमः नित्यशुद्धायै नमः नीरजादिपरिष्कृतायै नमः सावित्र्यै नमः सलिलावासायै नमः सागराम्बुसमेन्दिन्यै नमः रम्यायै नमः बिन्दुसरसे नमः अव्यक्तायै नमः बृन्दारक समाश्रितायै नमः उमासापत्न्यै नमः सपत्न्यै नमः शुभ्राङ्गना नमः श्रीमत्यै नमः
धवलाम्बरायै नमः आखण्डलवनावासायै नमः खण्डेन्दुकृतशेखरायै नमः अमृताकारसलिलायै नमः लीलालङ्घितपर्वतायै नमः विरिञ्चि कलशावासायै नमः त्रिवेण्यै नमः त्रिगुणात्मिकायै नमः सङ्गताघौघकामन्यै समन्यै नमः सङ्गदुन्दुभिनिःश्वासनायै नमः भीतिहेतवे नमः भाग्यजनन्यै नमः भिन्नब्रह्माण्डदर्पिण्यै नमः नन्दिन्यै नमः शीघ्रगायै नमः सिद्धायै नमः शरण्यायै नमः शशिशेखरायै नमः शाङ्कर्यै नमः सफरीपूर्णायै नमः भर्गमूर्ध्निकृतालयायै नमः भवप्रियायै नमः सत्यसन्धप्रियायै नमः हंसस्वरूपिण्यै नमः भगीरथसुतायै नमः अनन्तायै नमः शरच्चन्द्रनिभाननायै नमः ओङ्काररूपिण्यै नमः अतुलायै नमः क्रीडाकल्लोलकारिण्यै नमः स्वर्गसोपानशरण्यै नमः सर्वदेवस्वरूपिण्यै नमः अम्भप्रदायै नमः दुस्सहन्त्र्यै नमः शान्तिसन्तानकारिण्यै नमः दारिद्र्यहन्त्र्यै नमः शिवदायै नमः सीतायै नमः तापत्रयविमोचिन्यै नमः शरणागतदीनार्तपवित्रणायै नमः सुमुक्तिदायै नमः पापहन्त्र्यै नमः पावनाङ्ग्यै नमः परब्रह्मस्वरूपिण्यै नमः पूर्णायै नमः पुरातनायै नमः पुण्यायै नमः पुण्यदायै नमः पुण्यवाहिन्यै नमः जयायै नमः